इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे सागरोपाख्याने नाम अष्टमोऽध्यायः अथ नवमोऽध्यायः। श्रीशुक उवाच अंशुमाश्च तपस्तेपे गङ्गानयनकाम्यया कालं महान्तं नासक्नोत् ततः कालेन संस्थितः दिलीपस्तत्सुतस्तद्वत् दशक्तः कालमेयिवान् भगीरथस्तस्य पुत्रस्ते ते स सुमहत्तपः दर्शयामास तं देवे प्रसन्ना वरदास्मिते इत्युक्तः स्वमभिप्रायम् शशंसावनतो नृप कोऽपि धारयिता वेगम् पतन्त्या मे महीतले अन्यथा भूतलं भित्वा निपयास्ये रसातलं किं चाहं न भुवं यास्ये नरा मय्या मृजन्त्यघं मृजामि तदघं कुत्र राजंस्तत्र विचिन्त्यताम्। भगीरथ उवाच साधवो न्यासिनः शान्ता ब्रह्मिष्ठा लोकपावनाः हरत्यघं तेऽङ्गसङ्गात तेष्वास्ते ह्यगभिद्धरे धारयिष्यति ते वेगं रुद्रस्त्वात्मा शरीरिणां यस्मिन्नोतमिदं प्रोतं विश्वं साटीव तन्तुषु। इत्युक्त्वा स नृपो देवं तपसातोऽसयच्छिवं कालेनाल्पीयसा राजंस्तस्ये सह समतुष्यत तथेति राज्ञाभिहितं सर्वलोकहितः शिवः दधारावहितो गङ्गां पादपूतजलां हरे भगीरथः स राजर्षिर्निन्ये भुवनपाविनी यत्र स्वपितॄणां देहा भस्मीभूता स्म शेरते रथेन वायुवेगेन प्रयान्तं मनुधावते देशान् पुनन्ति निर्दग्धान् नाशिञ्चत् सगरात्मजान् यज्जलस्पर्शमात्रेण ब्रह्मदण्डहता अपि सगरात्मजा दिवं जग्मुः केवलं देहभस्मभिः भस्मीभूताङ्गसङ्गेन स्वर्यातः सगरात्मजाः किं पुनः श्रद्धया देवीं ये सेवन्ते धृतव्रताः न ह्येतत्परमाश्चर्यं स्वरधुन्या यदि होदितम् अनन्तचरणां भोज प्रसूताय भवच्छिदः सन्निवेश्य मनो यस्मिन् श्रद्धया मुनयो मलाः त्रैगुण्यं दुस्त्यजं हित्वा सद्यो यातास्तदात्मतां श्रुतो भगीरथ जज्ञे तस्य नाभो परोऽभवत् सिन्धुद्वीपस्ततस्तस्मात् अयुतायुस्ततोऽभवत् ऋतुपर्णो नलसखो योऽस्वविद्यामयान्नलात् दत्त्वाक्षहृदयं चास्मै सर्वकामस्तु तत्सुतः ततः सुदासत्तत्पुत्र मदयन्ती पतिन्नृप आहुरमित्रसहं यं वै कल्मासाङ्गघ्रिमुत्क्वचेत् वसिष्ठसापात्रक्ष भूदनपत्यः स्वकर्मणा। राजोवाच किं निमित्तो गुरुः शापः सोदासस्य महात्मनः एतद्वेदितुमिच्छामः कथ्यतां नरहो यदि। श्रीशुक उवाच सोदासो मृगयां कञ्चित् चरन् रक्षो जघानः मुमोच भ्रातरं सोऽथ गतः प्रतिचिकीर्षया स चिन्तयन्नघं राज्ञः सूदरूपधरो गृहे गुरुवे भोक्तु कामाय
पक्त्वा निन्ने नरामिषं परिवेक्ष्यमाणं भगवान् विलोक्या भक्ष्यमञ्जसा राजनमसपतः क्रुद्धो रक्षो येवं भविष्यसि रक्षः कृतं तद्विदित्वा चक्रे द्वादशवार्षिकं सोप्यपोञ्जलिनादाय गुरुं शप्तुं समुद्यतः वारितो मदयन्त्यापो रुषतिः पादयोर्जहो दिशः खामवनिं सर्वं पश्यञ्जीवमयं नृपः राक्षसंभावमापन्नः पादे कल्माशतां गतः व्यववायकाले ददृशे वनौको दम्पतिद्विजो क्षुरधातो जगृहे विप्रं तत्पत्न्याः कृतार्थवत् न भवान् राक्षसः साक्षात् ईक्ष्वाकूणं महारथः मदयन्त्यः पतिर्वीर नाम धर्मं कर्तुमर्हसि देहि मे पत्यकामाय अकृतार्थं पतिं द्विजं देहोऽयं मानुषो राजन् पुरुषस्याखिलार्थदः तस्मादस्य वदो वीर सर्वार्थवध उच्यते एष हि ब्राह्मणो विद्वांस्तपःशीलगुणान्वितः आरिराधायिषुर्ब्रह्मा महापुरुषसंज्ञितं सर्वभूतात्मभावेन भूतेष्वन्तर्हितं गुणैः सोऽयं ब्रह्मर्षिवर्यस्ते राजर्षि प्रवराद्विभो कथमर्हति धर्मज्ञ वधं पितुरिवात्मजः तस्य साधोरपापस्य भ्रूणस्य ब्रह्मवादिनः कथं वधं यथा बभ्रोर्मन्यते सन्मतो भवान् यद्ययं प्रियते भक्षस्तर्हि मां खादपूर्वतः न जीविष्ये विना येन क्षणं च मृतकं यथा एवं करुणभाषिण्या विलपन्त्या अनाथवत् व्याघ्रपशुमिवाखादात् सौदासः शापमोहितः ब्राह्मणी वीक्ष्य दिदिशुं पुरुषादेन भक्षितं शोचन्त्यात्मानुमुर्वीशम् अशपत कुपिता सति यस्मान्मे भक्षितः पापा कामार्ता यः पतिस्त्वया तवापि मृत्युराधानात् अधकृत् प्रज्ञदर्शितः एवं मित्रसहं सत्त्वा पतिलोकपरायण तदस्थीनि समिद्धेग्नौ प्रास्य भर्तुर्गतिं गता विशापो द्वादशाब्दान्ते मैथुनाय समुद्यतः विज्ञाय ब्राह्मणी शापं महिष्या स निवारितः तत ऊर्ध्वं सतत्याज स्त्रीसुखं कर्मणा प्रजाः वसिष्ठस्तदनुज्ञात मदयन्त्यां प्रजामधात् सा वै सप्तसमागर्भं मा बिभ्रन्न व्यजायत जघ्ने स्मनोदरं तस्याः सोऽस्मकस्तेन कथ्यते अस्मकान्मूलको जज्ञे यः स्त्रीभिः परिरक्षितः नारी कवच इत्युक्त निःक्षेत्रे मूलको भवत् ततो दशरथस्तस्मात् पुत्र एडविडस्ततः राजा विश्वसहो यस्य खड्वाङ्गश्चक्रवर्त्यभूत् यो देवैरर्थितो दैत्यान् नवधीरयुधि दुर्जयः मुहूर्तमायुराज्ञत्वै त्यस्वपुरं सन्दधे मनः न मे ब्रह्मकुलात्राणाः कुलदेवान्न चात्मजाः न श्रियो न मही राज्यं नादाराश्चातिवल्लभाः न बाल्येऽपि मतिर्मह्यम् अधर्मे रमते क्वचित् नापश्यमुत्तमश्लोकात् अन्यत् किञ्चन वस्त्वहं देव हि काममरो दत्तो मह्यं त्रिभुवनेश्वरेः
न वृणेतमहं कामं भूतभावनभावनः।